अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ताप्रसारणे। अथ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य दिल्ल्याम् अनेकासां विकासपरियोजनानाम् उद्घाटनं शिलान्यासं च कुर्यात्। आर्थिकरूपेण वञ्चितवर्गाय समर्पयेत् 75,600,000 नवनिर्मितानाम् आवासानां कुञ्चिकाः। रेलमन्त्री अश्विनी वैष्णवः असमराज्ये अनेकेषां रेलयानानां हरितध्वजप्रदर्शनपुरस्सरं सञ्चालनं समारभेत। तत्रैव असौ आकाशवाणी कोकराझारे 10 किलोवाट् FM ट्रान्स्मीटर् इति यन्त्रस्यापि कुर्यात् उद्घाटनम्। पर्वतेभ्यः सामान्यस्थलं यावत् भयङ्करः शीतप्रकोपः। दिल्लीं समेत्य सकलमपि निकटवर्ती क्षेत्रं शीतप्रकोपदुष्प्रभावितम्। ऋतुविज्ञानविभागेन प्रकाशिता नारङ्गवर्णीया सञ्चेतना। विदेशवार्तायां दक्षिणकोरिया देशस्य राष्ट्रपतेः योन सुक येओल इत्येतस्य समस्याः समेधिताः। महाभियोगं सम्मुखीकुर्वन् येओल इत्यसौ अधिकारिभिः निगडितः। समर्थकैः कृतं विरोधप्रदर्शनम्। अन्ते क्रीडावार्तायां सिडनी क्रिकेट निकषस्पर्धायाः प्रथमपाल्यां क्रीडातः भारतस्य नैव शुभारम्भः। यशस्वी जायसवालः अथ KL राहुलः अनुक्रमं 10-4 धावनाङ्कान् समर्ज्य क्रीडातः बहिः। साम्प्रतं वार्ताः विस्तरेण। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य एकदिवसीयां यात्राम् उद्दिश्य कर्णाटकराज्यं गच्छेत्। तत्र हि एकदिवसीये प्रवासावधौ राष्ट्रपतिः बेङ्गलूरुनगरे राष्ट्रियमानसिकस्वास्थ्यतन्त्रिकाविज्ञानसंस्थानस्य स्वर्णजयन्तीसमारोहे सहभागितां समाचरेत्। तत्रैव दिल्लीं प्रति प्रस्थानात् प्राक् राष्ट्रपतिः बेलगावी इत्यत्र KLET कर्करोगचिकित्सालयस्य अपि उद्घाटनं कुर्यात्। प्रधानमन्त्री नरेन्द्र मोदी अद्य दिल्ल्याम् अनेकासां विकासपरियोजनानाम् उद्घाटनं शिलान्यासं च कुर्यात्। अत्रान्तरे असौ दिल्लीस्थिते अशोक विहार स्थले मार्गेषु निवसतां कृते 65,600,000 नवनिर्मितानां गृहाणाम् उद्घाटनं कुर्यात्। अथ पात्रलाभार्थिभ्यः स्वाभिमानभवनस्य कुञ्चिकाः अपि समर्पयेत्। ततः परं प्रधानमन्त्री नरेन्द्र मोदी नगर पुनर्विकासपरियोजनाद्वयस्य उद्घाटनं समाचरेत्। सममेव प्रधानमन्त्री मोदी दिल्लीस्थिते द्वारकास्थले केन्द्रीयमाध्यमिकशिक्षामण्डलस्य एकीकृतकार्यालयपरिसरस्य अपि उद्घाटनं कुर्यात्। एषः परिसरः प्रायः 300 कोटिमूल्यव्ययेन निर्मितः अस्ति। एतदतिरिच्य प्रधानमन्त्री नरेन्द्र मोदी दिल्ली विश्वविद्यालये भूयोपि 600 कोटिमूल्यस्य नूतनस्य परियोजनात्रयस्य आधारशिलां स्थापयेत्। अत्र शिक्षायै अत्याधुनिकसुविधाः भविष्यन्ति। प्रधानमन्त्री नरेन्द्र मोदी पक्षतः अजमेर दरगाह इत्यत्र विशिष्टवस्त्रं समर्पितं स्यात्। अजमेर दरगाह इत्यत्र स्थलाय प्रधानमन्त्रिणा प्राप्तं विशिष्टं वस्त्रं नीत्वा केन्द्रीयमन्त्री किरण रिजिजू इत्येषः अथ भारतीयजनतापार्टीतिदलस्य अल्पसङ्ख्यकसमूहस्य राष्ट्रियाध्यक्षस्य सूचनाप्रसारप्रभारिः यासिर जिलानी इत्येषः निजामुद्दीन स्थिते औलिया दरगाह इत्यत्र प्राप्नुयाताम्। ततः परं विशिष्टं वस्त्रमिदम् अजमेर दरगाह इत्यत्र समर्पितं स्यात्। केन्द्रीय रेल सूचना प्रसारणम् अथ इलेक्ट्रॉनिक्स् सूचना प्रौद्योगिकी मन्त्री अश्विनी वैष्णवः अद्य असमे यात्रारतः वर्तते। निजयात्रावधौ अश्विनी वैष्णवः असमराज्ये सम्पर्कं समेधितुम् आधारभूतसंरचनायाः विकासं च वर्धितुं नैकेषु कार्यक्रमेषु प्रतिभागं कुर्यात्। असौ गुवाहाटी रेलस्थासनात् गुवाहाटी न्यू लखीमपुर जनशताब्दी एक्सप्रेस न्यू बोंगाईगांव गुवाहाटी पैसेंजर रेलयानाय तिनसुकिया नाहर
लागून् एक्स्प्रेस् रेलयानाय च हरितध्वजं प्रदर्शयेत्। तत्रैव केन्द्रीयमन्त्री गुवाहाटीनगरे तेतेलिया ROB इत्यस्य लोकार्पणमपि कुर्यात्। एतदतिरिच्य केन्द्रीयमन्त्री आकाशवाणी कोकराझार इत्यत्र 10 किलोवाट् FM ट्रान्स्मीटर् इत्यस्य उद्घाटनेन समं नेशनल इंस्टीट्यूट ऑफ इलेक्ट्रॉनिक्स एंड इन्फॉर्मेशन टेक्नोलॉजी इति मानितविश्वविद्यालयस्य आभासिकम् उद्घाटनं कुर्यात्। केन्द्रीयमन्त्री जगीरोड स्थितस्य टाटा सेमीकण्डक्टर फैक्ट्री इति उद्योगपरिसरम् उपेत्य पूर्वोत्तर सीमान्त रेल विभागस्य अनुवर्तमानानां परियोजनानां समीक्षामपि कुर्यात्। दिल्ली विश्वविद्यालयस्य फाउंडेशन इत्यस्य प्रथमः समर्पणसमारोहः श्वः दिल्ली विश्वविद्यालयस्य दीक्षान्तभवने आयोजयिष्यते। कार्यक्रमे मुख्य अतिथिरूपेण केन्द्रीयमन्त्री धर्मेन्द्र प्रधानः भागं स्वीकरिष्यति। इदं गौरवपूर्णम् आयोजनं दिल्ली विश्वविद्यालयस्य तादृशछात्राभ्यः याः अनाथ एकलाभिभावकानां सन्ततिभ्यः दृष्टिबाधितछात्राभ्यः च लैपटॉप टैबलेट यन्त्राणां वितरणस्य अपि साक्षी भविष्यति। कार्यक्रमे विश्वविद्यालयाय पूर्णतः समर्पितम् एकम् एम्बुलेन्स् इति रुग्णवाहनस्य अनावरणम् अथ कमेमोरेटिव वॉल्यूम ऑफ डोनर्स क्रॉनिकल 2024 इत्यस्य अपि विमोचनं विधास्यते। अस्मिन् कार्यक्रमे दिल्ली विश्वविद्यालयस्य कुलपतिं प्रोफेसर योगेश सिंघं समेत्य फाउंडेशन इत्यस्य निदेशकमण्डलस्य समेऽपि सदस्याः उपस्थास्यन्ते। तीर्थराज प्रयागस्थले महाकुंभ मेलायाः समायोजनं समारब्धं भविष्यति। एतन्निध्याय तत्र सजवं सज्जताः समाचर्यमाणाः सन्ति। नैव केवलं देशतः प्रत्युत विदेशेभ्यः अपि अत्र प्रभूतसंख्यायां श्रद्धालवः संगमनगरे प्रयागराजस्थले प्राप्स्यन्ति। अत्रान्तरे कुम्भमेलकस्य स्वच्छतायै पर्यावरणस्य सन्तुलनार्थं च विश्व हिंदू परिषदा एकं नवम् अभियानं समारब्धमस्ति। एतस्य अभियानस्य नाम एक थाली एक थैला स्वच्छ महाकुंभ भव्य महाकुंभ प्रदूषण रहित महाकुंभ इति अस्ति। अभियानस्य माध्यमेन देशस्य कुम्भमेलके श्रद्धालुभ्यः स्थालिकाः स्यूतकानि च प्रदास्यन्ते। अभियानस्य मुख्यमुद्देश्यं प्रदूषणमुक्त गंगायाः निर्माणम् अस्ति। ऋतुवार्तायां तावत् उत्तरभारते शीतप्रकोपपरा सञ्चेतना प्रकाशितं गता। पर्वतेषु जायमानेन हिमपातेन सम्पूर्णे अपि उत्तरभारते शीतप्रकोपः प्रवर्धते। तावत् हिमाचलप्रदेशस्य पर्वतीयक्षेत्रेषु न्यूनतमतापमानं शून्यतः अल्पं समङ्कितं गतम्। ऋतुविज्ञानविभागेन आगामिनं दिनत्रयं यावत् पर्वतीयराज्येषु वृष्ट्या समं हिमपातस्य अपि सम्भावना प्रकटिता अस्ति। विदेशवार्तायां दक्षिणकोरियादेशस्य राष्ट्रपतेः यून सुक येओस इत्येतस्य समस्याः समेधिताः जाताः। तावत् महाभियोगं सम्मुखीकुर्वन् येओस इत्यसौ तत्र अधिकारिभिः निगडितः अस्ति। एतन्निध्याय समर्थकैः तत्र विरोधप्रदर्शनं कृतम्। साम्प्रतं खेलवार्तायां बॉर्डर गावस्कर क्रिकेट निकष श्रृंखलायाः पंचमे अन्तिमे च द्वन्द्वे भारतेन पणकं विजित्य कन्दुकक्षेपणं स्वीकृतम्। श्रृंखलायाः अन्तिमा स्पर्धा सिडनी क्रिकेट प्रांगणे अनुवर्तते। भारतीयदलस्य नायकेन जसप्रीत बुमराह इत्यनेन पणकं विजित्य धावनाङ्कनिर्माणं स्वीकृतम्। भारतीयदलस्य आरम्भः प्रतिकूलः जातः। केएल राहुलः धावनाङ्कचतुष्टयम् एव अर्जयत्। स्ट्राक इत्यमुना केएल राहुलः बहिः कृतः। अन्तिमवार्ताः लेखनं यावत् भारतेन एकस्य क्रीडकस्य हानौ 11 धावनाङ्काः अधिगताः। तावत् सिडनी निकषस्पर्धायां भारतीयदलेन क्रीडकद्वय परिवर्तनं कृतम्। नियमितेन नायकेन रोहित शर्मणा नैव क्रीडितुं निर्णीतम्। तदीयस्थानेषु शुभमन गिल इत्यसौ दले सम्मिलितः भवेत्। तत्रैव आकाशदीपस्य स्थाने प्रसिद्ध कृष्णा इत्येतस्मै अवसरः प्रदत्तः। भारतीयदलम् इमां स्पर्धां विजित्य श्रृंखलायां समानतां विधाय बॉर्डर गावस्कर ट्रॉफी इति स्मारकम् इति स्वस्मै संरक्षितुं वाञ्छेत्।
एतद्वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।